ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च। कल्यतां मम कुरुष्व तावतीं कल्यते भवतु पासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया तव तुष्टिमाप्नुयाम्। ब्रह्मचर्यदृढतादिभिर्यमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः सारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापहृत्या स्महे भवतु पासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतः धारयेम मुहुर्मुहुः तेन भक्तिरसमन्तरात्रतामुद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वत्प्रपुस्तुतिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्पदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीमुन्मिषन्मधुरता कृतात्मनां सान्द्रमोदर स्वरूपाम सान्द्रमोदरसरूपमान्तरौ ब्रह्मरूपमयि त्वेव भासते तत्समास्वदनरूपिणीं स्थितिं तत्समाधिमयि विश्वनायक आश्रिता पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लसत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् तत्समाधिविजयेतु यः पुनर्मंशुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यज सुषुम्नया शनैः लिङ्गदेहमहि तस्य सञ्जन्नतः लीयते त्वयि परे निराग्रह ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलक्षपक्षकैरुत्तरायणजुषा च दैवतैः प्रापितो रविपतं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोत्तमहरालये यथा शेषवक्त्रदहनोष्मणाध्यते ईयते भवतु पाश्रयस्तदा वेदसः पदमथः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महो निलद्यो महत्प्रकृतिसप्त कावृतीः तत्तदात्मकतया विशन्तु कियाति ते पदमनावृतौ विभो अस्थिरादिगदिमीदृशि वृजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मगभवद् गुणोदयानुच्चरन्तमनिलेश पाहि माम्। ఇది శ్రీమన్నారాయణీయే అష్టాంగయోగవర్ణనం యోగసిద్ధివర్ణనం చేతి
चतुर्थं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चमं दशकं विराट्पुरुषोत्पत्तिवर्णनम् व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायाल्लयम् नो मृत्युश्च तदामृदञ्च समभून्नाह्नो न रात्रे स्थितिः तत्रैकत्वमशिष्यथा किल पुरा परानन्दप्रकाशात्मना कालकर्मगुणाश्च जीवनिवहा विश्वं च कार्यविभो तिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः तेषां नैव वदन्त्य सत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिल शिला द्रष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधु तस्या सहायक्रियाम् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् तत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोध निष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोदि बहुलं विष्णो भवत्प्रेरणात् सोऽहं चक्रिगुणाक्रमा त्रिविददा मासाद्य वैकारिकः भूयस्तैजसतामयस्थाविति भवन्नाद्येन तत्त्वात्मना एवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यस्विनः अग्नीन्द्राच्युतमित्रकान् विधि स्त्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यान्वितम् तच्छान्तःकरणं विभो तव बलात् तत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दात् व्योमततस्तसर्जित विभो सम्पश्यन्ततो मारुतम् तस्माद्रूपमतो महोऽथ च रसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनादाध्याद्य धर्मान्वितं भूदग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च दाताः पृथक् नोषे कुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वन्नानाविधसुक्तिभिर्नुतगुणः तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डव्यदाः
अण्डन्तत्खलु पूर्वसृष्टसलिले तिष्ठः सहस्रां समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपौ विराडाह्वयन् मूर्धनिवहे निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपः समां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ षष्ठमं दशकं विराट्देहस्य जगदात्मत्ववर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोद्गदेशमभिधेव रसातलन्ते गुल्पद्वयं खलु महातलमद्भुतात्मन् जङ्गे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलद्वितलातले द्वे शोणीतलं जगन्मम्भरमङ्गनाभिः वक्षश्च चक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु पालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्त छन्दांसि केशवघनास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽस्मि युगलं तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्ठौ तारागणाश्च दशनाशमनश्च दंष्ट्राम् मायाविलासहसितं स्वसितं समीरः जिह्वा जलौ वचनमीश सकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुकरन्ध्रमग्निः देवाभुजास्तनुयुगं तव धर्मदेवः पृष्टं स्वधर्म इह देवमनःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष सुक्षिसमुद्रनिवहावसनन्तु सन्ध्ये शेफ प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नकास्ते अस्त्युष्ट्रसैन्धवमुखागमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहु चारूरुयुग्मचरणं करुणाम्बुधे संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाट्यस्तरित्य सरित्समुदयस्तव क्षरोम ईयादिवपुर निर्वचनीयमीश ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मबुभुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरिन्दिरोगान् इति श्रीमन्नारायणीये विराट्देहसज जगदात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते
नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च। एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयम्। यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकम् यो भूत्पीतरजो विकारविकसन्नानासि सृक्षारस्तः सोऽयं विश्वविसर्गतत्तबहृतः हृदयः सम्पश्यमानः स्वयं बोधः कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत्तं जगतां पते तपतपेत्येवं हि वैहायसीं वाणीमेनमशिश्रवस्तुतिसुखां कुर्वन् तपः प्रेरणात् कोऽसौ मामवदत् पुमानिधि जला पूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीक्षितवथा वाक्यार्थमुत्पश्यता दिव्यवर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाद्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दजरीत यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभ्रावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमणिः श्यामावतातस्मिषः नानाभूषणरत्नदीपितदिशो राजत्तिमानालयाः भक्तिप्राप्त तदा विधोन्नतपदा जीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वमशल कमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा तत्पादाम्बुजसौरभैककुतुका लक्ष्मी स्वयर्लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवं तत्ते पदं देहि मे तत्रैवं प्रदिदर्शिते निजपते रत्नासनाद्यासितम् वासत्कोटिलसत्किरीटकुवकटकाद्या कल्पधी श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणं कारणं विश्वेशान्तवरूपमैक्षतविधिस्तत्ते विभो भातु मे कालाम्बोदकलाय कोमलरुचिचक्रे चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् प्रष्टुस्तुष्टिकरौवपुस्तव विभो मद्रोगमुद्वासये दृष्ट्वा सम्भृतसम्भ्रमः कमलभूस्तत्पादपाथोरुहे हर्षावेशवसंवदो निपतितः प्रीत्या कृतार्थी जानात्येव मनीषितं मम विभो ज्ञानन्तदा पादय द्वैताद्वैत भवत्स्वरूपपरमित्याचष्ट तन्त्वां भजे आताम्रे चरणे विनम्रमथताम्
तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रस्तोष्य नितरां तच्चित्तगूढस्वयं दृष्टौ तं समुदैरयस्त भगवन्नुल्लासयोल्लागताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्ततं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते